ॐ नमश्चण्डिकाय। अथार्गलास्तोत्रम्। ॐ अस्य श्री अर्गलास्तोत्रमन्तस्य विष्णुऋषि अनुष्टुप्छन्दा श्रीमहालक्ष्मी देवता श्रीजगदम्बा प्रीत्यर्थे सप्सति पाठं गत्वैं जपे विनियोगा। ॐ नमश्चण्डिकाय। मार्कण्डेयोवाच। ॐ जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सुधा नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वते देवी कालरात्रि नमोऽस्तुते। मधुकैटभविद्राव्युधात्रवरदे नमः। रूपं देहि जयं देहि यशो देहि दशो जयि। महिषासुरनिर्णाशी भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि दशो जयि। रक्तबीजवदे देवी चण्डमुण्डविनाशिनीं रूपं देहि जयं देहि यशो देहि दशो जयि। शुम्भस्य निशुम्भस्य धूम्राक्षस्य च मर्दिनी रूपं देहि जयं देहि यशो देहि दशो जयि। वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि दशो जयि। अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनीं रूपं देहि जयं देहि यशो देहि दशो जयि। नतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि दशो जयि। विष्णुभक्त्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनीं रूपं देहि जयं देहि यशो देहि दशो जयि। चण्डिके सततं ये त्वामर्चन्तीह भक्तितः रूपं देहि जयं देहि यशो देहि दशो जयि। देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दशो जयि। विदेहि दुषितां नाशं विदेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि दशो जयि। विदेहि देवि कल्याणं विदेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि दशो जयि। सुरासुरशुरो रत्ना निघ्रष्टचरणेऽम्बिके रूपं देहि जयं देहि यशो देहि दशो जयि। विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि दशो जयि। प्रचण्ड दैत्यदर्पग्ने चण्डिके प्रताय मे रूपं देहि जयं देहि यशो देहि दशो जयि। चतुर्भुजे चतुर्भक्त संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दशो जयि। कृष्णे संस्तुते देवी शश्वद्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि दशो जयि। हिमाचलसुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दशो जयि। इन्द्राणीपति सद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि दशो जयि। देवी प्रचण्ड दोर्दण्ड दैत्यतापविनाशिनीं रूपं देहि जयं देहि यशो देहि दशो जयि। देवी भक्तजनोद्दाम दत्तानन्दोऽम्बिके रूपं देहि जयं देहि यशो देहि दशो जयि। पत्नीं मनोरमां देवी मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वा तु मह स्तोत्रं पठेन्नरा स तु सप्तशती संख्यामवरमाप्नोति सम्पदाम्। ॐ इति देव्यार्गलास्तोत्रं सम्पूर्णम्। ॐ नमश्चण्डिकाय।